अथ श्रीमद्भागवतमहापुराणं स्कन्दं 5 अध्यायं 9 अथ पञ्चमस्कन्दः नवमोऽध्यायः। श्रीशुक उवाच। अथ कस्यचित् द्विजपरस्य अंगिरः प्रवरस्य शमदमतपस्वाध्याय अध्ययन त्याग संतोष तितिक्षा प्रश्रय विद्य अनसूय आत्मज्ञानानंद युक्तस्य आत्मसदृश श्रुत शीलाचार रूप औदार्यगुणा नवसोदर्या अंगजा बभूवुः मिथुनञ्च यवीयस्यां भार्यायाम्। यस्तु तत्र पुमांस्तं परमभागवतं राजर्षि प्रवरं भरतम् उत्सृष्ट मृगशरीर चरमशरीरेण विप्रत्वं गतमाहुः। तत्रापि स्वजन संगाच्छ भृशम् उद्विजमानो भगवतः कर्मबन्ध विध्वंसन श्रवण स्मरण गुण विवरण चरणारविन्दयुगलं मनसा विदधदात्मनः प्रतिघातमाशङ्कमानो भगवद् अनुग्रहेण अनुस्मृत स्वपूर्वजन्म आवलिः आत्मानम् उन्मत्त जडान्ध बधिरस्वरूपेण दर्शयामास लोकस्य। तस्यापि हवा आत्मजस्य विप्रः पुत्रस्नेहानुबद्धमना समावर्तनात् संस्कारान् यथोपदेशं विदधान उपनीतस्य च पुनः शौच आचमनादीन् कर्म नियमान् अनभिप्रेतानपि समशिक्षयत् अनुशिष्टेन हि भाव्यं पितुः पुत्रेणेति। स चापि तदुह पितृसन्निधौ एव आसध्रीचीनमिव स्म करोति छन्दांसि अध्यापयिष्यन् सह व्याहृतिभिः सप्रणवशिरस्त्रिपदीं सावित्रीं ग्रैष्मवासन्तिकान् मासान् अधीयानम् अपि असमवेतरूपं ग्राहयामास। एवं स्वतनुज आत्मनि अनुरागावेशितचित्तः शौचाध्ययन व्रत नियम गुर्वनल शुश्रूषणादि औपकुर्वाणककर्माणि अनभियुक्तान्यपि समनुशिष्टेन भाव्यम् इति असत् आग्रहः पुत्रम् अनुशास्य स्वयं तावद् अनधिगत मनोरथः कालेन अप्रमत्तेन स्वयं गृह एव प्रमत्तः उपसंहृतः। अथ यवीयसी द्विजसती स्वगर्भजातं मिथुनं सपत्न्या उपन्यस्य स्वयं अनुसंस्थया प्रतिलोकमगात्। पितरि उपरते भ्रातर एनम् अतत्प्रभावविदः स्त्रय्यां विद्यायामेव पर्यवसितमतयो न परविद्यायां जडमतिरिति भ्रातुः अनुशासननिर्बन्धान् न्यवृत्सन्तः। स च प्राकृतैः द्विपदपशुभिः उन्मत्तजडबधिरेति अभिभाष्यमाणो यदा तदनुरूपाणि प्रभाषते कर्माणि च स कार्यमाणः परेच्छया करोति विष्टितो वेतनतो वा याञ्छया यदृच्छया ओपसादितम् अल्पं बहुमृष्टं कदन्नं वा अभ्यवहरति परं न इंद्रियप्रीतिनिमित्तं नित्यनिवृत्तनिमित्त
स्वसिद्धिविशुद्ध अनुभव आनन्दस्वात्मलाभ अधिगमः सुखदुः खयोः द्वन्द्वनिमित्तयोः असम्भावितदेहाभिमानः। शीतोष्णवातवर्षेषु वृष इव अनावृताङ्गः पीनः संहननाङ्गः स्थण्डिलसंवेशनान् उन्मर्दनामज्जन रजसा महामणिरिव अनभिव्यक्तब्रह्मवर्चसः कुपटावृतकटिः उपवीतेन उरुमषिणा द्विजातिरिति ब्रह्मबन्धुरिति संज्ञया तज्ज्ञ जनावमतो विचचार। यदा तु परत आहारं कर्मवेतनत ईहमानः स्वभ्रातृभिरपि केदारकर्मणि निरूपितः तदपि करोति किन्तु न समं विषमं न्यूनम् अधिकमिति वेदकणपिण्याकफलीकरण कुल्माष स्थाली पुरीशादीनि अपि अमृतवत् अभ्यवहरति। अथ कदाचित् कश्चिद् वृषलपतिः भद्रकाళ్यै पुरुषपशुम् आलभत अपत्यकामः। तस्य ह दैवविमुक्तस्य पशोः पदवीं तदनुचराः परिधावन्तो निशीथसमये तमसा आवृतायाम् अनधिगतपशव आकस्मिकेन विधिना केदारान् वीरासनेन मृगवराहादिभ्यः संरक्षमाणम् अंगिरः प्रवरसुतम् आपश्यन्। अथ त एनम् अनवद्यलक्षणम् अवमृश्य भर्तृकर्मनिष्पत्तिं मन्यमाना बद्ध्वा रशनया चण्डिकागृहम् उपनिन्युः मुदा विकसितवदनाः। अथ पणयस्तं स्वविधिन अभिषिच्य अहतेन वाससा आच्छाद्य भूषण अनुलेप स्रक् तिलकादिभिः उपस्कृतं भुक्तवन्तं धूपदीपमाल्य लाज किसलय अंकुरफल उपहार उपेतया वैशसंस्थया महता गीतस्तुति मृदंग पणव घोषेण च पुरुषपशुं भद्रकाళ్याः पुरत उपवेशयामासुः। अथ वृषलराजपणिः पुरुषपशोः असृग आसवेन देवीं भद्रकाळीं यक्ष्यमाणः तद् अभिमन्त्रितम् असिम् अतिकरालं निशितम् उपाददे इति तेषां वृषलानां रजस्तमः प्रकृतीनां धनमदरज उत्सिकमनसां भगवत्कलावीरकुलं कदर्थीकृत्य उत्पथेन स्त्वैरं विहरतां हिंसाविहाराणां कर्म अतिदारुणं यद्ब्रह्मभूतस्य साक्षात् ब्रह्मर्षिसुतस्य निर्वैरस्य सर्वभूतसुहृदः सूनायाम् अपि अननुमतम् आलम्बनं तदुपलभ्य ब्रह्मतेजस अतिदुर्विषहेण दन्दह्यमानेन वपुषा सहसा उच्चचाट सैव देवी भद्रकाली। भृशम् अमर्षरोषावेश रभस विलसित भ्रुकुटी विटपकुटिलदंष्ट्रारुण ईक्षणाटोप अतिभयानकवदना हन्तु कामे वेदं महाट्टहासम् अतिसंरम्भेण विमुञ्चन्ति तत उत्पत्य पापीयसां दुष्टानां वृषलानां तेनैवासिना
వివృక్ణశీర్షాం గలాత్ స్రవంతం అసృగాసవం అత్యుష్ణం సహగణేన నిపీయ అతిపాన మద విహ్వల ఉచ్చైస్తరాం స్వపార్షదైః సహ జగౌ ననర్త చ విజహార చ శిరః కందుకలీలయా. ఏవమేవ ఖలు మహత్ అభిచారాతిక్రమః కార్త్స్యేన ఆత్మని ఫలతి. న వా ఏతత్ విష్ణుదత్త మహదద్భుతం యదసంభ్రమః స్వశిరచ్ఛేదన ఆపతితేపి విముక్తదేహాది ఆత్మభావ సుదృఢ హృదయ గ్రంథీనాం సర్వసత్వసుహృదాత్మానాం నిర్వైరాణాం సాక్షాత్ భగవతా అనిమిషారివరాయుధేన అప్రమత్తేన తైస్తైర్భావైః పరిరక్ష్యమాణానాం తత్పాదమూలం అకుతశ్చిత్ భయం ఉపసృతానాం భాగవత పరమహంసానాం. ఇది శ్రీమద్భాగవతే మహాపురాణే పారమహంస్యాం సంహితాయాం పంచమస్కందే జడభరతచరిత్రే నవమోऽధ్యాయः. శ్రీహరయే నమః. శ్రీహరయే నమః. శ్రీహరయే నమః. గోపికా జీవనస్మరణం గోవింద గోవింద. సద్గురునాథ్ మహారాజ్ కీ జై. రాధే రాధే.